श्रीगणेशाय नमः। विष्णोर्दिव्यसहस्रनामस्तोत्रम्। श्रीवेदव्यास उवाच। ॐ अस्य श्री विष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यास भगवान् ऋषिः अनुष्टुप् छन्दः। श्रीमहाविष्णुः परमात्मा श्रीनारायणो देवता अमृतासूद्भवो भानुरिति बीजम् देवकी नन्दनः तिष्ठेति शक्तिः उद्भवः शोभनो देवः इति परमो मन्त्रः शङ्खबृन्नन्दगी चक्रे कीलकम् सारङ्गधन्वा गदाधरः इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामसामगः सामेति कवचम् आनन्द परं ब्रह्मेति योनिः ऋतुः सुदर्शनः कालः इति दिग्बन्धनम् श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुर्प्रीत्यर्थे सहस्रनाम स्तोत्र पाठे विनियोगः। ॐ श्री परमात्मने नमः। ॐ यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे वैशम्पायन उवाच। श्रुत्वा धर्माणशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं व्याप्येकं परायणम् स्तुवन्ता कमर्चन्ता प्राप्नुर्मानवा शुभम् को धर्मः सर्वधर्माणां भवता परमो मतः किं जपनमुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषा सततोत्थितः तमेव चार्चयन् नित्यं भक्त्याः पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यश्च यजमानश्च मेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षस्तुवेच्चे नरः सदा परमं यो महत्तेजा परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानाभ्यो यया पिता यथा सर्वाणि भूतानि भवत्यादियुगागमे यस्मिश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम सहस्रांश वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकी सुतः अमृतासूद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियोजयेत् विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभुवत् प्रभो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः
पूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसी वपु श्रीमान् केशवः पुरुषोत्तमः सर्वा सर्वासिभस्ताणुर्भूतादिनिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरेश्वरः स्वयंभू शम्भुरादित्या पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभो विश्वकर्मा मनस्तष्टा स्तविष्टा स्थिरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रदर्दनः प्रबोधस्त्रीककुब्धामा पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठा श्रेष्ठा प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी वेधामी विक्रमाक्रमः अनुत्तमा धुराधरसा कृतज्ञा कृतिरात्मवान् सुरेशा शरणं शर्मा विश्वरेता प्रजा भवः आसंवत्सरो व्याला प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषा कपिनेयात्मा सर्वयोगविधिश्रिता वसुर्वसुमना सत्या समात्मा समिता समः अमोघा पुण्डरीकाक्ष वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवा अमृता शाश्वतस्थाणुर्वरारोहो महातपः सर्वगा सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदभ्यांगो वेदांगो वेदवित्कविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षा कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दृष्ट चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्गदनादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसु उपेन्द्रो वामनः प्रांशुरमोघा शुचिरुर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेदो वेद्य सदा योगे वीरः माधवो मधो अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यपु श्रीमान् मे आत्मा महाधृत् महेश वासो मही भरता श्रीनिवास सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविन्दां पते मरेचिर्दमनो हंसा सुवर्णो भुजगोत्तमः हिरण्यनाभा सुतपा पद्मनाभा प्रजापतिः अमृत्यु सर्वदिक्सिंहासन्धाता सन्धिमानस्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धामा सत्या सत्यपराक्रमः निमिषो निमिषस्तग्भिर्वाचस्पतिरुदारधे अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रवान् आवर्तनो निवृतात्मा संवृत संप्रतर्दनः आसंवर्तको वह्निरनिलो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वदृग् विश्वविग्विभो सत्कर्ता सत्कृता साधुर्जैनुर्नारायणो नरः असंख्येयो प्रमेयात्मा श्रेष्ठा श्रेष्ठ गच्छुते सिद्धार्था सिद्ध संकल्पा सिद्धिदा सिद्ध साधनः वृषाहि वृषपो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूप बृहद्रूप सुपविष्टा प्रकाशनः ओजस्तेजो धुतिधरा प्रकाशात्मा प्रतापनः रिद्ध स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युते अमृतासोद्भवो भानो ससबिन्धु सुरेश्वरः औषधं जगतः सहितो सत्यधर्मा पराक्रमः भूतभव्यवत्नाता पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदः प्रभु युगादिकृत युगावर्तो नैकरूपो महत्स्वनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजेत् इष्टो विशिष्टा श्रेष्ठेष्टा स्कन्धे नहुसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रत्युतः प्राणा प्राणदो वासभानुजः अपां निधिरधिष्ठानमप्रमन्ता प्रतिष्ठितः स्कन्धः स्कन्धधरो दुर्यो वरदो वायुवाहनः
वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारासुरासुरिजनेश्वरः अनुकूला सता वर्ता पद्मी पद्मनिवेक्षणः पद्मनाभो रवीन्द्राक्ष पद्मगर्भः शरीरभृत् महर्षि वृद्धो वृद्धात्मा महोक्षो गरुडध्वजः अतुलो सम्भवो भीमा संयज्ञो हविर्हरे सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् वितासनः उद्भवो चोपडो देवाश्रे गर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानासस्तानस्तानदो ध्रुवः परर्धे परम स्पष्टस्तुष्टा पुष्टा शुभेक्षणः रामो विरामो बिरजो मार्गो नेयो नयो नयः वीरा शक्तिवतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठा पुरुषः प्राण प्राणदो प्रणवः पृथो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतो सुदर्शनः काला परमेष्टि परिग्रह उग्रा संवत्सलो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्तानो प्रमाणं बीजमव्ययम् अर्थो नरतो महाकोशो महाभोगो महाधनः अनिर्वर्णस्तविष्टो भूर्धर्यूपो महामकः नक्षत्रनेमि नक्षत्रे क्षमा क्षमा समीहनः यज्ञज्ञो महेजश्च कृतो सत्रा सतां गते सर्वदर्शे विभुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रता सुमुखा सूक्ष्मा सुघोषा सुगता स्फुरेत् मनोहरो जितक्रोधो वीरबाहुर्दारुणः स्वापदा सवसो व्यापैनाकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्से रत्नगर्भो धनेश्वरः धर्मभुग्धर्मकिद्धर्मे सदमक्षरमक्षरम् अभिज्ञाता सहस्रासुरविधाता कृतलक्षणः गभस्तनेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभिर्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरबोधभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमा पुरुषिदपुरुषोत्तमः विनयो जया सत्यसन्ध्यो दसारा सात्वतां पते जीवो विनेतां साक्षी मुकुन्दो वितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महाराज स्वाभाव्योजिता मित्र प्रमोदनः आनन्दो नन्दनो नन्दा सत्यधर्मात्र विक्रमः महर्षि कपिलाचार्यो कृतज्ञो मेदिनीपतिः त्रिपदश्रितसाध्यक्षो महाशृङ्गा कृतान्तकृत् महाबराहो गोविन्दासुषेणः कनकाङ्गदे गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेद्या साङ्गोजितः कृष्णो दृढा सङ्कर्षणोच्युतः वर्णो वारुणो वृक्षा पुष्कराक्षो महामना भगवान् भगः नन्दे वनमाली हलायुधा आदित्यो ज्योतिरादित्या सहिष्णुर्गतिसत्तमः सुधन्वाखण्ड परशुरदारुणो द्रविडप्रदः दुष्पृक् सर्वदिग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगा साम निर्वाणं भेषजं भिषग् सन्न्यासकृच्छमा शान्तो निष्ठा शान्तिपरायणः शुभाङ्गा शान्तिदा त्वष्टा कुवदा कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ते निवृतात्मा संक्षेप्ता चेम कृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपते श्रीमताम्बरः श्रीदा श्रेषा श्रीनिवासा श्रीनिधे श्रीविभावनः श्रीधरा श्रीकरा श्रेया श्रीमालोक्यत्रयाश्रयः स्वक्षा स्वक्षदानन्दो नन्दिर्ज्योतिगणेश्वरः विदितात्मा विधेयात्मा सत्कीर्तिर्छिन्न संशयः उदेना सर्वतश्चक्षुरनीशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिसमानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरता प्रद्युम्नो वितविक्रमः कालनेमिनिः वीरासूरा सौर्यदेश्वरः त्रिलोकात्मा त्रिलोकेशा केशवः केशिहा हरिः कामदेवा कामपाला कामी कान्ता कृतागमः अनिर्देश्यो पुरुर्विष्णुर्वेरोदन्तो ददञ्जयः ब्रह्मण्यो ब्रह्मकिद् ब्रह्म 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 विवर्धनम् ब्रह्मविद् ब्राह्मणो ब्राह्मणे ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः
महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तभ्यः स्तव प्रिय स्तोत्रम स्तुते स्तोत्रमृण प्रिय पूर्णा पूर्णयितां पुण्य पूर्णकीर्तिरधामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदो वासुदेवो वसुर्वसुमनाहवे सद्गते सत्कृते सत्ता सद्भूते सत्परायणं सूरसेनो युधश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेव सर्वासो निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोत्थापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता सतमूर्ते सताननः एको नैका स्वः किं यत्तत्पद्मनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे वीरः विषमाशून्यो धृताशीलश्चलाचलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेजदो धन्या सत्यमेधाधराधरः तेजो वृक्षो द्युतिधरः सर्वशास्त्रवृताम्बरः पग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्भावश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदग्विदेकपात् समावर्तो निवृत्तात्मा दुर्जन्यो दुतविक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसाराङ्गा सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्नाभा सुलोचनः अर्को वाजसना शृङ्गी जयन्ता सर्वबीजये सुवर्णबिन्दुरक्षोभ्य सर्ववागेश्वरेश्वरः महाहर्दो महागर्तो महाभूतो महानिधिः कुमुदा कुन्दरा कुन्दा पर्जन्यो पावनो निलः अमृता सोमृतोपो सर्वज्ञ सर्वतोमुखः सुलभा सुमृता चिद्दा चतुर्दे शत्रुतापनः न्यग्रोधो दुन्दरो स्वत्तश्चाणुरान्धरण्यशोधनः सहस्रार्थे सप्तजीवा सप्ताधो सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृत स्थूलो गुणवृन्निर्गुणो महान् अधृता स्वधृता स्वाक्षा प्रागवंशो वंशवर्धनः भारभृत्कथितो योगी योगी स सर्वकामदः आश्रमाश्रमणा क्षामा सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितां दमः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्या सत्यधर्मपरायणः अभिप्राय प्रियारोह प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिर्सुरुचिर्हुत विभो रविर्विरोचनः सूर्य सविता रविलोचनः अनन्तो हुत भुग्भोग्धा सुखदो नैग्रजो अनिर्वर्णा सदामर्षै लोकाधिष्ठानमद्भुतः सनातन तमः कपिरः कपिरव्ययः स्वस्तिदा स्वस्तिकृ स्वस्ते स्वस्ति भोग स्वस्ति दक्षिणः हराद्रा कुण्डली चक्रे मिक्रवर्जुत्सासनः शब्दातिका शब्दसः शिशिरः सर्वरीकरः अक्रूरापेसलो दक्षो दक्षिणः दक्षिणाम्बरः विद्वत्तमो भीतभयः पुण्यः सर्वणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तस्यरचितमन्युर्भयापः चतुरस्तो गभीरात्मा विदिशोऽप्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रचिराङ्गदः जननो जन्मनादिभिर्भीमो भीम पराक्रमः आधारनिलयो दाता पुष्पः सः प्रजागरः ऊर्ध्वङ्गः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविधेकात्मा जन्म मृत्युजरातिगः भूर्भुवत्सातरस्तारा सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृति यज्ञकृति यज्ञे यज्ञभुग् यज्ञसाधनः यज्ञान्तकृति यज्ञगुह्यामन्मन्नाद एव च आत्मयोनि स्वयं जातो वैकानः श्यामगायनः देवके नन्दनः तष्टाचिते सा पापनाशनः शङ्खबृन्नन्दके चक्रे सारङ्गधनुवा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधः। ॐ श्रीगणेशाय नमः। नारायणस्तुतिः शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं
लक्ष्मीकान्तं कमलनयनं योगिविर्ध्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशवा गोविंद गरुड़ध्वज गुणनिधे दामोदर माधवा। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुंठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ रामतपोवनादिगमनं हृत्वा मृगकाञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणं बाले निर्दलनं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद्रावणकुम्भकर्णहननम् एतद्विरामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनम् मायापूतन जीवितापहरणम् गोवर्धनोद्धारणम् कंसोच्छेदन कौरवादिहननं कुन्तीसुता पालनम् एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतम्। कस्तूरीतिलकं ललाटे पटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकङ्करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिमिन्दुवदनं वर्हावतंसप्रियं श्रीवत्साङ्कुमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुनादनपुरं दिव्याङ्गभूषं भजे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णो शिरसा चतुर्भुजं त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव
त्वमेव सर्वं मम देव देव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। ॐ श्री गणेशाय नमः। विष्णोर्दिव्य सहस्रनाम स्तोत्रम् श्री वेदव्यास उवाच। ॐ अस्य श्री विष्णोर्दिव्य सहस्रनाम स्तोत्र महामन्त्रस्य श्री वेदव्यास भगवान् ऋषिः अनुष्टुप् छन्दः। श्री महाविष्णुः परमात्मा श्री नारायणो देवता अमृतासूद्भवो भानुरिति बीजम् देवकी नन्दनः तिष्ठेति शक्तिः उद्भवः शोभनो देवः इति परमो मन्त्रः। शङ्खबृन्नन्दकी चक्रे कीलकम् सारङ्ग धन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसाम सामगः सामेति कवचम् आनन्द परं ब्रह्मेति योनिः ऋतुः सुदर्शनः कालः इति दिग्बन्धनम् श्री विश्वरूप इति ध्यानम् श्री महाविष्णुर्प्रीत्यर्थे सहस्रनाम स्तोत्र पाठे विनियोगः। ॐ श्री परमात्मने नमः। ॐ यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्माण शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं व्याप्येकं परायणम् स्तुवन्तः कं कमर्चन्तः प्राप्नुर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषा सततोत्थितः तमेव चार्चयन्नित्यं भक्त्याः पुरुषमव्ययम्। ध्यायन् स्तुवन्नमस्यश्च यजमानश्च मेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम्। लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षस्तुवेच्चे नरः सदा। परमं यो महत्तेजा परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानाभ्यो यया पिता। यथा सर्वाणि भूतानि भवत्यादियुगागमे यस्मिश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम सहस्रांश वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकी सुतः। अमृतासूद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामा हृदयं तस्य शान्त्यर्थे विनियोजयेत्।
विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभुवत्प्रभो भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपु श्रीमान् केशवः पुरुषोत्तमः सर्वाशिवस्ताणुर्भूतादिनिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरेश्वरः स्वयंभू शम्भुरादित्या पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभो विश्वकर्मा मनस्तष्टा स्तविष्टा स्थिरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रदर्दनः प्रबोधस्त्रेककुब्धामा पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठा श्रेष्ठा प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी वेधामी विक्रमाक्रमः अनुत्तमधुराधरसा कृतज्ञा कृतिरात्मवान् सुरेशा शरणं शर्मः विश्वरेता प्रजाभवः आसंवत्सरो व्याला प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धा सिद्धि सर्वादिरच्युतः वृषा कपिमेयात्मा सर्वयोगविधिश्रिता वसुर्वसुमना सत्या समात्मा समिता समः अमोघा पुण्डरीकाक्ष वृषकर्मः वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवा अमृता शाश्वतस्थाणुर्वरारोहो महातपः सर्वगा सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदभ्याङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षा कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दृष्टचतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्गदनादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसु उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेदो वेद्य सदा योगे वीरः माधवो मधो अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यपु श्रीमान् मे आत्मा महाधृत् महेश वासो मयि भरता श्रीनिवास सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविन्दां पते मरेचिर्दमनो हंसा सुवर्णो भुजगोत्तमः हिरण्यनाभा सुतपा पद्मनाभा प्रजापतिः अमृत्यु सर्वदिक्सिंहासन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धामा सत्या सत्यपराक्रमः निमिषो निमिषस्तग्भिर्वाचस्पतिरुदारधे अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रवान् आवर्तनो निवृतात्मा संवृत सम्प्रतर्दनः आसंवर्तको वह्निरनिलो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वदृग् विश्वविग्विभो सत्कर्ता सत्कृता साधुर्जैनुर्नारायणो नरः असंख्येयो प्रमेयात्मा श्रेष्ठा श्रेष्ठ गच्छुते सिद्धार्था सिद्ध संकल्पा सिद्धिदा सिद्ध साधनः वृषाहि वृषपो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः सुभजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूप बृहद्रूप सुपविष्टा प्रकाशनः ओजस्तेजो धुतिधरा प्रकाशात्मा प्रतापनः हृदय स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युते अमृतासोद्भवो भानो ससबिन्धु सुरेश्वरः औषधं जगतः सहितो सत्यधर्मा पराक्रमः भूतभव्यवत्नाता पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदः प्रभु युगादिकृतयुगावर्तो नैकरूपो महत्स्वनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तयेत्
इष्टो विशिष्टा श्रेष्ठेष्टा स्कंडे नहुसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युता पृथ्वा प्राणा प्राणदो वासभानुजः अपां निधिरधिष्ठानमप्रमन्ता प्रतिष्ठितः स्कन्धा स्कन्धधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारासुरासुरिजनेश्वरः अनुकूला सता वर्ता पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्द्राक्ष पद्मगर्भः शरीरभृत् महर्षिवृद्धो वृद्धात्मा महोक्षो गरुडध्वजः अतुलो सम्भवो भीमा संयज्ञो हविर्हरे सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् वितासनः उद्भवो चोपडो देवाश्रे गर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानासस्तानस्तानदो ध्रुवः परर्धे परम स्पष्टस्तुष्टा पुष्ट शुभेक्षणः रामो विरामो बिरजो मार्गो नेयो नयो नयः वीराशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठा पुरुषः प्राणा प्राणदो प्रणवः पृथो हिरण्यगर्भा शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतो सुदर्शनः काला परमेष्टि परिग्रह उग्रा संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्तानो प्रमाणं बीजमव्ययम् अर्थो नरतो महाकोशो महाभोगो महाधनः अनिर्वर्णस्तविष्टो भूर्धर्यूपो महामकः नक्षत्र नेमि नक्षत्रे क्षमा चामा समेहनः यज्ञज्ञो महेजश्च कृतो सत्रा सतां गतिः सर्वदर्शे विभुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रता सुमुखा सूक्ष्मा सुघोषा सुगता स्फुरेत् मनोहरोजितक्रोधो वीरबाहुरुदारुणः स्वापदा सवसो व्यापैनाकात्मा नैककर्म कृत् वत्सलो वत्सलो वत्से रत्नगर्भो धनेश्वरः धर्मभुग्धर्मकिद्धर्मे सदमक्षरमक्षरम् अभिज्ञाता सहस्तासुरविधाता कृतलक्षणः गभस्तनेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभिर्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरबोधवृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमा पुरुजितपुरुषोत्तमः विनयो जया सत्यसन्ध्यो दसारा सात्वतां पते जीवो विनेतां साक्षी मुकुन्दो वितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महाराज स्वाभाव्योजिता मित्र प्रमोदनः आनन्दो नन्दनो नन्दा सत्यधर्मात्र विक्रमः महर्षि कपिलाचार्यो कृतज्ञो मेदिनीपतिः त्रिपदश्रितसाध्यक्षो महाशृङ्गा कृतान्तकृत् महाबराहो गोविन्दा सुषेणा कनकाङ्गदेः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेद्यासाङ्गोजितः कृष्णो दृढा सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षा पुष्कराक्षो महामना भगवान् भगः नन्दे वनमाली हलायुधा आदित्यो ज्योतिरादित्या सहिष्णुर्गतिसत्तमः सुधन्वाखण्ड परशुरदारुणो द्रविडप्रदः दुष्पृक् सर्वदिग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगा साम निर्वाणं भेषजं भिषग् सन्न्यासकृच्छमा शान्तो निष्ठा शान्तिपरायणः शुभाङ्गा शान्तिदा त्वष्टा कुवदा कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ते निवृतात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपते श्रीमताम्बरः श्रीदा श्रीसा श्रीनिवासा श्रीनिधे श्रीविभावनः श्रीधरा श्रीकरा श्रेया श्रीमालोक्यत्रयाश्रयः स्वक्षा स्वक्षदानन्दो नन्दिर्ज्योतिगणेश्वरः विदितात्मा विधेयात्मा सत्कीर्तिर्छिन्न संशयः उदेन सर्वतश्चक्षुरनीशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिसमानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथा प्रद्युम्नो वितविक्रमः कालनेमिनिः वीरासूरा शौर्यदेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपाला कामी कान्ता कृतागमः अनिर्देश्यो पुरुर्विष्णुर्वीरो दन्तो धनञ्जयः
ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनम् ब्रह्मविद् ब्राह्मणो ब्राह्मणे ब्रह्मज्ञो ब्राह्मण प्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तभ्यः स्तवा प्रियः स्तोत्रम् स्तुते स्तोत्रामृण प्रियः पूर्णा पूर्णयितां पुण्या पूर्णकीर्तिरधामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गते सत्कृते सत्ता सद्भूते सत्परायणम् सूरसेनो युधश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेव सर्वासो निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोत्थापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता सतमूर्ते सताननः एको नैकासवः किमि यत्तत्पद्मनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे वीरः विषमाशून्यो धृताशीलश्चलाचलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधामेजदो धन्या सत्यमेधाधराधरः तेजो वृक्षो धुतिधरः सर्वशास्त्रवृताम्बरः पग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्भावश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदग्विदेकपात् समावर्तो निवृत्तात्मा दुर्जन्यो दुतविक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसाराङ्गा सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरा सुन्दो रत्नाभासुलोचनः अर्को वाजसना शृङ्गी जयन्ता सर्वबीजये सुवर्णबिन्दुरक्षोभ्य सर्ववागेश्वरेश्वरः महाहर्दो महागर्तो महाभूतो महानिधिः कुमुदा कुन्दरा कुन्दा पर्जन्यो पावनो निलः अमृतासोऽमृतोपो सर्वज्ञ सर्वतोमुखः सुलभा सुवृता छिद्दा चतुर्दे शत्रुतापनः न्यग्रोधो दुन्दरो स्वत्तश्चाणुरान्धन्यशोधनः सहस्रार्थे सप्तजीवा सप्ताधो सप्तवाहनः अमोटेरनघो चिन्त्यो भयकृत् भयनाशनः आणुर्बृहत्कृत स्थूलो गुणवृन्निर्गुणो महान् अधृता स्वधृता स्वाक्षा प्रागवंशो वंशवर्धनः भारभृत्कथितो योगी योगी स सर्वकामदः आश्रमाश्रमणः क्षामा सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितान्दमः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विका सत्या सत्यधर्मपरायणः अभिप्राय प्रियारोह प्रियकृत् प्रेतिवर्धनः विहाय सगतिर्ज्योतिर्सुरुचिर्हुतवेग्विभो रविर्विरोचनः सूर्या सविता रविलोचनः अनन्तो हुतभुग्भोग्धा सुखदो नैग्रजोग्रजः अनिर्वर्णा सदामर्षै लोकाधिष्ठानमद्भुतः सनातन तमः कपिरः कपिरव्ययः स्वस्तिदा स्वस्तिकृ स्वस्ते स्वस्ति भोक् स्वस्ति दक्षिणः हराद्रा कुण्डली चक्रे मिक्रवर्जुत्सासनः शब्दातिका शब्दसः शिशिरः सर्वरीकरः अक्रूरापेशलो दक्षो दक्षिणः दक्षिणाम्बरः विद्वत्तमो भीतभयः पुण्यः सर्वणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तशिरजितमन्युर्भयापः चतुरस्तो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भोर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जन्मनादिभिर्भीमो भीम पराक्रमः आधारनिलयो दाता पुष्पः सः प्रजागरः ऊर्ध्वङ्गा सद्पदाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविधेकात्मा जन्म मृत्युजरातिगः भूर्भुवत्स्वातरस्तारा सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृति यज्ञकृति यज्ञे यज्ञभुग् यज्ञसाधनः यज्ञान्तिकृति यज्ञगुह्यामन्मन्नाद एव च आत्मयोनि स्वयं जातो वैकानः श्यामगायनः देवके नन्दनः तष्टाचितेता पापदासनः शङ्खबृन्नन्दके चक्रे सारङ्गधनुवा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः